ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हृदिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र भ्वादिप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्य अस्माकं क्रमे तत्र 73तमः पाठः गतपाठः प्रवृत्तः। अस्मिन् 73तमे पाठे तावत् सर्वादौ अस्माभिः कचि काचि दीप्तिबन्धनयोः इति धातुद्वयं पठितं। ततः मचमुचि कल्कने इति अग्रे धातुद्वयं पठितं। मचि इति च धातुः धारणोच्छ्रायपूजनेषु अर्थेषु पठितः। ततः पचि व्यक्तीकरणे इति अग्रिमः धातुः पठितः। ष्टुचप्रसादे इति एकः धातुः पठितः। ऋज गतिस्थानार्जनोपार्जनेषु इति च अग्रिमः धातुः पठितः। तत्र ऋजधातोः लिटि आनृजे इति आनृजे आनृजाते आनृजिरे एवं रीत्या रूपाणि भवन्ति। अतः तत्र वार्तिकम् एकं पठितं। नुडुविदहु ऋकारैकदेशो रेफो हल्त्वेन गृह्यते। नाम यदा ऋकारैकदेशोऽपि ऋजधातोः रेफः यः वर्तते सः हल्त्वेन यदा गृहीतः भविष्यति तदा तत्र नाम नुडागमः भविष्यति। तस्मान् नुड्द्विहलः इत्यस्य द्विहल्त्वं पुरस्कृत्य प्रवृत्तिः भविष्यति। अतः अयं विशेषः तत्र उक्तः। सम्यक्। ततः ऋजि भृजि भर्जने इति एतद्धातुद्वयम्। एजृदीप्तौ इति च अन्यः एकः धातुः इति च धातुः पठितः। अस्य धातोः रूपाणि दृष्टानि। एवञ्च ऊनसप्तत्युत्तरशततमात् कचि इति धातोः आरभ्य ऊनाशीत्युत्तरशततमः एज् इति धातुं यावत् अस्माभिः गते पाठे तत्र रूपाणि उक्तानि। अधुना अग्रिमस्य पाठस्य आरम्भात् पूर्वं गतपाठस्य अन्ते व्याख्यागताः काः पङ्क्तयः पठिताः ताः एकवारं पश्यामः। तत्र एजृभ्रेजृभ्राजृ इति आद्ययोः हृदित्वं नाग्लोपि इत्यर्थं। तृतीयस्य तु अकारेत्कत्वे अपि आत्मनेपदं सिद्ध्यति। हृदित्वस्य न किञ्चित् फलमस्ति। न च नाग्लोपि इति चङ्परेणो उपधाह्रस्वः फलं भवितुमर्हति। भ्राजभास इत्यादिना तत्र उपधाह्रस्वविकल्पस्य वक्ष्यमाणत्वात् इति तत्र उक्तम्। ततः इतः अग्रे यद्यपि व्याख्यायाम् ईजधातुः आरब्धः वर्तते परन्तु ततः पूर्वम् अस्माभिः भ्रेजृ इति धातोः अपि च ततः अनन्तरं भ्राजृ इत्यपि वर्तते। तयोः अपि धातोः रूपाणि वक्तव्यानि सन्ति। सम्यक्। तर्हि तत्र भ्रेजृ इति योऽयं धातुः तस्य रूपाणि अधुना वयं वदामः। अत्र
आम् तत्र लट्लकारे धातौ मूलावस्थायामेव एकारः अस्ति, अतः अत्र भ्रेजते भ्रेजेते भ्रेजन्ते भ्रेजसे भ्रेजेथे भ्रेजध्वे भ्रेजे भ्रेजावहे भ्रेजामहे एवं लटि रूपाणि। ततः तत्र लिटि तदेव भ्रेज भ्रेज ए भे भ्रेज ए ह्रस्वः ए च इघ्रस्वादेशे इति शास्त्रबलात् ह्रस्वो भवति। बिभ्रेज ए नैव तदेव अभ्यासकार्यं सर्वं भवति, जष्ट्वादिकं ह्रस्वः अपि भवति। बिभ्रेज ए बिभ्रेजे इति रूपं भवति। अतः बिभ्रेजे बिभ्रेजाते बिभ्रेजिरे बिभ्रेजिषे बिभ्रेजाथे बिभ्रेजिध्वे बिभ्रेजे बिभ्रेजिवहे बिभ्रेजिमहे इत्येवं रूपाणि अत्र ज्ञेयानि। तदनन्तरं लुट् भ्रेजिता भ्रेजितारो भ्रेजितारः भ्रेजितासि भ्रेजितासे भ्रेजितासाथे भ्रेजिताध्वे भ्रेजितास्वहे भ्रेजितास्महे भ्रेजितास्वहे भ्रेजितास्महे भ्रेजिताहे भ्रेजितास्वहे भ्रेजितास्महे। सम्यक्। तदनन्तरं लृट् भ्रेजिष्यते भ्रेजिष्येते भ्रेजिष्यन्ते भ्रेजिष्यसे भ्रेजिष्येथे भ्रेजिष्यध्वे भ्रेजिष्ये भ्रेजिष्यावहे भ्रेजिष्यामहे। ततः लुट् भ्रेजतां भ्रेजेतां भ्रेजन्तां भ्रेजस्व भ्रेजेथां भ्रेजध्वं भ्रेजै भ्रेजावहै भ्रेजामहै। सम्यक्। लङ् नैव भ्रेजताम् इत्यादीनि मया लोटि इति वक्तव्यं। सम्यक्, लोटि उक्तानि। अस्तु। तदनन्तरं लङ् अभ्रेजत अभ्रेजेताम् अभ्रेजन्त अभ्रेजथाः अभ्रेजेथाम् अभ्रेजध्वम् अभ्रेजे अभ्रेजावहि नैव आम् आम् एतन्न भवति अभ्रेजावहि अभ्रेजामहि। ततः लिङ् भ्रेजेत भ्रेजेयातां भ्रेजेरन् भ्रेजेथाः भ्रेजेयाथां भ्रेजेध्वं भ्रेजेय भ्रेजेवहि भ्रेजेमहि। आशीर्लिङ् भ्रेजिशीष्ट भ्रेजिषीयास्तां भ्रेजिशीष्ट भ्रेजिषीयास्तां भ्रेजिषीरन् भ्रेजिशीष्ठाः भ्रेजिषीयास्तां भ्रेजिषीध्वं भ्रेजिषीय भ्रेजिषीवहि भ्रेजिषीमहि। सम्यक्। तदनन्तरं लुङ् अभ्रेजिष्ट अभ्रेजिषाताम् अभ्रेजिषत अभ्रेजिष्ठाः अभ्रेजिषाथाम् अभ्रेजिष्ठ्वम् अभ्रेजिषि अभ्रेजिष्वहि अभ्रेजिष्महि। लृङ् अभ्रेजिष्यत अभ्रेजिष्येताम् अभ्रेजिष्यन्त अभ्रेजिष्यथाः अभ्रेजिष्येथां नैव पुनः वदामि प्रथमपुरुषे अभ्रेजिष्यत अभ्रेजिष्येताम् अभ्रेजिष्यन्त अभ्रेजिष्यथाः अभ्रेजिष्येथाम् अभ्रेजिष्यध्वम् अभ्रेजिष्ये अभ्रेजिष्यावहि अभ्रेजिष्यामहि। समीचीनम्। दीप्त्यर्थकेषु अयं द्वितीयः धातुः पठितः। इतोपि बहवः सन्ति, परन्तु अत्र नाम अत्र एकः एज्रि इति पूर्वं गतपाठे पठितः, अधुना भ्रेज्रि इति, अपि च भ्राज्रि इति। अपि च भ्रेज्रि इति धातोः पठनात् आरभ्य भुवादिप्रकरणस्य अस्य चतुस्सप्ततितमस्य पाठस्यापि आरम्भः जातः भवति इत्यपि वयं बुद्धौ स्थापयेम। अस्तु। अग्रे धातुः वर्तते भ्राजृदीप्तौ। तस्य रूपाणि सुगमानि एव इति कृत्वा तत्र मूलेन उक्तानि। मूले एजाञ्चक्रे इति एजृधातोः रूपम् एकम् उक्तं वर्तते, तानि तु अस्माभिः गतपाठे एव उक्तानि। अस्तु। भ्राजृधातोः कथं रूपाणि इति चेत् भ्राजते भ्राजेते भ्राजन्ते भ्राजसे भ्राजेथे भ्राजध्वे भ्राजे भ्राजावहे भ्राजामहे। लटि बभ्राजे अभ्यासादिकार्यं कृत्वा बभ्राजे बभ्राजाते बभ्राजिरे बभ्राजिषे बभ्राजाथे बभ्राजिध्वे बभ्राजे बभ्राजिवहे बभ्राजिमहे। ततः
भ्राजिता भ्राजितारो लुट् भ्राजिता भ्राजितारो भ्राजितारः भ्राजितासे भ्राजितासाथे भ्राजितात्वे भ्राजिताहे भ्राजितास्वहे भ्राजितास्महे। तदनन्तरं लृट् लुटः अनन्तरं लृट् भ्राजिष्यते भ्राजिष्येते भ्राजिष्यन्ते भ्राजिष्यसे भ्राजिष्येथे भ्राजिष्यत्वे भ्राजिष्ये भ्राजिष्यावहे भ्राजिष्यामहे। लोट् भ्राजतां भ्राजेतां भ्राजन्तां भ्राजस्व भ्राजेतां भ्राजत्वं भ्राजयि भ्राजावहै भ्राजामहै। ततः अग्रे लङ्लकारः अभ्राजता अभ्राजेताम् अभ्राजन्त अभ्राजथाः अभ्राजेथाम् अभ्राजत्वम् अभ्राजे अभ्राजावहि अभ्राजामहि। लिङ् भ्राजेत भ्राजेयातां भ्राजेरन् भ्राजेथाः भ्राजेयाथां भ्राजेध्वं भ्राजेय भ्राजेवहि भ्राजेमहि। तदनन्तरं आशीर्लिङ्गि भ्राजिशिष्ट भ्राजिषीयास्तां भ्राजिषीरन् भ्राजिशिष्ठाः भ्राजिषीयास्तां भ्राजिषीध्वं भ्राजिषीय भ्राजिषीवहि भ्राजिषीमहि। लुङि अभ्राजिष्ट अभ्राजिषाताम् अभ्राजिषत अभ्राजिष्ठाः अभ्राजिषाताम् अभ्राजिष्ठम् अभ्राजिषि अभ्राजिष्वहि अभ्राजिष्महि। एवं खलु। ततः तत्र लृङ् अभ्राजिष्यत अभ्राजिष्येताम् अभ्राजिष्यन्त अभ्राजिष्यथाः अभ्राजिष्येताम् अभ्राजिष्यध्वम् अभ्राजिष्ये अभ्राजिष्यावहि अभ्राजिष्यामहि। सम्यक्। ततः अग्रे धातुः वर्तते द्व्यशीत्यधिकशततमः धातुः ईज् इति। ईज् गतिकुत्सनयोः व्याख्याता अत्र किञ्चित् कथयन्नस्ति। ईज गति इति अलघुपदत्वान्न गुणः अस्तु ईजते नाम लटि लटः एकं रूपं दत्तवान् अस्ति। ईजते ईजेते ईजन्ते ईजसे ईजेथे ईजध्वे ईजे ईजावहे ईजामहे। कर्णाटकराज्ये ईजते अर्थात् ईज इति शब्दस्य प्रयोगः तरणार्थे क्रियते। तरणमपि एकप्रकारेण गतिविशेषः एव वर्तते, परन्तु अत्र तु गतिकुत्सनयोः गत्यर्थकः कुत्सार्थकश्च वर्तते, निन्दार्थोऽपि वर्तते। सम्यक्। ततः अग्रे ईजाञ्चक्रे इति एकं रूपं लिटः रूपं मूले प्रदत्तं वर्तते खलु। तद्विषये व्याख्याता कथयति इजादेश्च इत्यां नाम इजादेश्च गुणतोर्च्छः इत्यनेन सूत्रेण आमः अनुप्रयोगो भवति इति भावः। अतः तत्र तदेव नाम ईजाञ्चक्रे ईजाञ्चक्राते ईजाञ्चक्रिरे ईजाञ्चक्रिषे ईजाञ्चक्राथे ईजाञ्चक्रिठ्वे ईजाञ्चक्रे ईजाञ्चक्रिवहे ईजाञ्चक्रिमहे। भूधातोः अनुप्रयोगे ईजां बभूव ईजां बभूवतुः ईजां बभूवुः ईजां बभूविथ ईजां बभूवथुः ईजां बभूव ईजां बभूविव ईजां बभूव ईजां बभूविव ईजां बभूविम। अस्धातोः अनुप्रयोगे ईजामास ईजामासतुः ईजामासुः ईजामासिथ ईजामासथुः ईजामास ईजामास ईजामासिव ईजामासिम। सम्यक्। ततः लिटि लुटि लुटि ईजिता ईजितारो ईजितारः ईजितासे ईजितासाथे ईजितात्वे ईजिताहे ईजितास्वहे ईजितास्महे। लृटि ईजिष्यते ईजिष्येते ईजिष्यन्ते ईजिष्यसे ईजिष्येथे ईजिष्यध्वे ईजिष्ये ईजिष्यावहे ईजिष्यामहे। लोटि ईजताम् ईजेताम् ईजन्ताम् ईजस्व ईजेथाम् ईजध्वम् ईजै ईजावहै ईजामहै। ततः लङि ऐजत ऐजेताम् ऐजन्त ऐजथाः ऐजेथाम् ऐजध्वम् ऐजे ऐजे ऐजावहि ऐजामहि।
विधिलिङ्गि ईजेत ईजेयाताम् ईजेरन् ईजेधाः ईजेयाथाम् ईजेध्वम् ईजेय ईजेवहि ईजेमहि आशीर्लिङ्गि ईजिषीष्ट ईजिषीयास्ताम् ईजिषीरन् ईजिषीष्ठाः ईजिषीयास्थाम् ईजिषीध्वम् ईजिषीय ईजिषीवहि ईजिषीमहि लुङि नाम तद् यथा लङि आडागमः भवति तद्वत् लुङि अपि आडागमः लृङि अपि लुङि ऐजिष्ट ऐजिषाताम् ऐजिषत ऐजिष्ठाः ऐजिषाथाम् ऐजिध्वम् ऐजिषि ऐजिष्वहि ऐजिष्महि ततश्च लृङि ऐजिष्यत ऐजिष्येताम् ऐजिष्यन्त ऐजिष्यथाः ऐजिष्येथाम् ऐजिष्यध्वम् ऐजिष्ये ऐजिष्यावहे ऐजिष्यावहि ऐजिष्यामहि सम्यक् व्याख्याता अग्रे कथयति वर्चादयः एकविंशतिर्गताः नाम अनुदात्तेतः इतः परं वर्चादयः भवन्ति इति खलु पूर्वमुक्तम् अतः ते एकविंशतिः अत्र सम्पन्नतां गताः इति भावः सम्यक् अग्रे व्याख्याता इङ्गितं करोति द्विसप्ततिरिति मूले उक्तं पश्यन्तु अथ द्विसप्ततिर्व्रज्यन्ताः परस्मैपदिनः इति शुच इत्यतः आरभ्य व्रज इति एकः धातुः अग्रे पठिष्यते व्रजि इति धातुः तदन्ताः तावत्पर्यन्ताः इतः अग्रे द्विसप्ततिः अथवा द्वासप्ततिः धातवः परस्मैपदिनः वर्तन्ते इति भावः एवं खलु अतः तेषां धातूनां रूपाणि अधुना वयं वदामः व्याख्याता कथयति चवर्गीयान्ताः इति शेषः नाम इतः अग्रे द्विसप्ततिः अपि धातवः चवर्गीयान्ताः अस्माभिः पठिष्यन्ते एवं खलु तत्र शुचशोक इति प्रथमः धातुः अस्ति शुचशोके तस्य एकं क्रियापदं दत्तं वर्तते शोचति व्याख्याता कथयति स्मृत्वा क्लेशः शोकः इति स्मरणं कृत्वा यः क्लेशः जायते सः शोकः इत्युच्यते शोचति इति कथयति वियुक्तं पित्रादिकं स्मृत्वा क्लिश्नाति इत्यर्थः वियुक्तम् अर्थात् यत् पित्रादिकं नाम यः पित्रादिकः वर्तते तं पित्रादिकं स्मृत्वा यः वियुक्तं नाम दिवङ्गतः वा अथवा वियोगे कश्चन वर्तते येन यस्मात् वियोगः प्राप्तः तत् स्मृत्वा क्लिश्नाति क्लेशं प्राप्नोति तस्मिन् अर्थे अयं शुच इति धातुः भवति सम्यक् तर्हि तत्र शोचति शोचतः शोचन्ति शोचसि शोचथः शोचथः शोचामि शोचावः शोचामः शोचामि शोचावः शोचामः एवं लिटि तत्र शुच सम्यक् तिप्तिपः णलः अवशिष्यते शुच पुगन्तलोपदगुणः शु शोच तत्र हलादिशेषः अपि कर्तव्यः पूर्वं शुशोच शुशोच एवं रूपम् एवं खलु द्विवचने बहुवचने तु पुगन्तलोपदगुणः न भविष्यति सम्यक् यतोहि परतः कित् वर्तते लिट् पित् लिट् तु कित् न भवति अपित् लिट् एव कित् भवति इति असंयोगा लिट् कित् इत्यपि स्मर्तव्यम् अतः द्विवचने शुशुचतुः शुशुचुः बहुवचने मध्यमपुरुषे शुशोचितः शुशुचथुः शुशुच उत्तमपुरुषे शुशोच शुशुचिव शुशुचिम सम्यक् एवं खलु ततः लुट् शोचिता शोचितारु शोचितारः शोचितासि शोचितास्थः शोचितास्थः शोचितास्मि शोचितास्वः शोचितास्मः लृट् शोचिष्यति शोचिष्येते अत्र लघुपदगुणः सर्वत्र एवं खलु यथा लटि कृतः तद्वत्
शोचिष्यति शोचिष्यतः शोचिष्यन्ति शोचिष्यसि शोचिष्यथः शोचिष्यथः शोचिष्यामि शोचिष्यावः शोचिष्यामः लोट शोचतु शोचतात् शोचतां शोचन्तु शोचतात् शोचतं शोचत शोचानि शोचावः शोचामः सम्यक् नैव शोचानि शोचाव शोचामः नित्यङ्गितः लोटो लङ्वति इति भवति खलु लोटो लङ्वति नित्यङ्गितः अग्रे लङ् अशोचत् एवं खलु शपत्रापि भवति अतः लघुपदगुणः भविष्यति अशोचत् अशोचताम् अशोचन् अशोचः अशोचतम् अशोचत अशोचम् अशोचाव अशोचामः सम्यक् विधिलिङ्गि शोचेत् शोचेतां शोचेयुः शोचेः शोचेतं शोचेत शोचेयं शोचेव शोचेम आशीर्लिङ्गि शुच्यात् शुच्यास्तां शुच्यासुः शुच्याः शुच्यास्तं शुच्यास्त शुच्यासं शुच्यास्व शुच्यास्म लुङि लघुपदगुणः भविष्यति अत्र अशोचीत् अशोचिष्टाम् अशोचिषुः अशोचिः अशोचिष्टम् अशोचिष्ट अशोचिषम् अशोचिष्व अशोचिष्म लृङि तत्र अशोचिष्यत् अशोचिष्यताम् अशोचिष्यत् अशोचिष्यताम् अशोचिष्यन् अशोचिष्यः अशोचिष्यतम् अशोचिष्यत अशोचिष्यम् अशोचिष्याव अशोचिष्याम सम्यक् इति लृङि च रूपाणि अत्र अवगन्तव्यानि अस्तु अधुना अग्रिमं धातुं पश्यामः कुचशब्द इति मूले उक्तं खलु कुचशब्दे तारे तारे इत्युक्तं मूले व्याख्याता कथयति शब्दनं शब्दः एवं खलु तदनन्तरं चुकोच चुकुचतुः अकोचित् इति लिटः लुङः च रूपाणि प्रदाय तारे इति मूलमुक्तं तर्हि तत्र तारे नाम कोऽर्थः नाम यथा सङ्गीते मध्यमस्वरः तत्र किमपि भवति खलु मध्यममन्द्रकतार् एवं खलु मध्यमस्वरः मन्द्रकस्वरः तारस्वरः नाम उच्चस्वरः अतः तद्वत् प्रकृतेपि अयं धातुः तारार्थे नाम तदेव उच्चस्वरार्थे उच्चशब्दार्थे अयं कुचधातुः तत्र प्रयोक्तव्यः सम्यक् अस्तु अत्र लटि कोचति कोचतः कोचन्ति लघुपदगुणः भविष्यति एवं खलु कोचसि कोचथः कोचथः कोचामि कोचावः कोचामः सम्यक् तदनन्तरं लटः अनन्तरं तत्र लिट् भवति खलु अतः तत्र तदेव चुकोच चुकुचतुः चुकुचुः चुकोचितः चुकुचथुः चुकुच चुकोच चुकोचिव चुकुचिव चुकुचिम चुकुचिव चुकुचिम गुणः न भवति यतोहि द्विवचने बहुवचने गुणः न भवति इति स्मर्तव्यम् अस्तु अग्रे गुणः भविष्यति प्रायः सर्वत्र विधि आशीलिङ्गकारे तु न भविष्यति एवं खलु तत्र किञ्चित् जागरूकैः भाव्यं यथा शुच्यात् शुच्यास्ताम् इत्यादीनि एवं खलु यतोहि तत्र किदाशिषि इत्यनेन किद् भवति आसुटः अतः अस्तु कोचिता कोचितारो कोचितारः कोचितासि कोचितास्थः कोचितास्थः कोचितास्मि कोचितास्वः कोचितास्मः इति लुटि कोचिष्यति कोचिष्यतः कोचिष्यन्ति कोचिष्यसि कोचिष्यथः कोचिष्यथः कोचिष्यामि कोचिष्यावः कोचिष्यामः इति लृटि ततः अग्रे लुट् भवति नैव आं लोट् भवति कोचतु कोचतात् कोचतां कोचन्तु कोच कोचतात् कोचतं कोचत कोचानि कोचाव कोचामः ततः विधिलिङ् कोचेत् कोचेतां कोचेयुः कोचेः कोचेतं कोचेत कोचेयं कोचेव कोचेम आशीर्लिङ्गि गुणः न भविष्यति लघुपदगुणः न भविष्यति अतः कुच्यात् कुच्यास्तां कुच्यासो कुच्याः कुच्यास्तं कुच्यास्त नैव
कुच्यात् कुच्यास्तां कुच्यासुः कुच्याः कुच्यास्तं कुच्यास्त कुच्यासं कुच्यास्व कुच्यास्म लुङि अकोचीत् अकोचिष्टाम् अकोचिष्टा अकोचीः अकोचिष्टम् अकोचिष्टा नैव नैव प्रथमपुरुषस्य बहुवचने अकोचिषुः सम्यक् अस्तु उत्तमपुरुषे अकोचिषम् अकोचिष्व अकोचिष्म ततः लृङ् लकारः अकोचिष्यत् अकोचिष्यताम् अकोचिष्यन् अकोचिष्यः अकोचिष्यथा अकोचिष्यतम् अकोचिष्यत अकोचिष्यम् अकोचिष्याव अकोचिष्याम सम्यक् ततः अग्रे कुरुञ्च कुञ्च कुरुञ्चेति मूले पश्यन्तु कुञ्च कुरुञ्च एकः धातु कुञ्च इति वर्तते द्वितीयः कृञ्च इति अस्ति कुञ्च कृञ्च कौटिल्याल्पीभावयोः इति कथयति नाम कौटिल्यार्थे अयं धातुः भवति अल्पीभावे नाम न्यूनीभावे च अयं धातुः प्रयुज्यते सम्यक् अस्तु नाम अयं धातुः कर्मकः भवति तद् धात्वर्थेन ज्ञायते अपि च सेट् तु अस्ति एव परस्मैपदी अपि अस्ति अस्तु तत्र व्याख्याता कथयति उभावपि चवर्गपञ्चमौ पदौ नाम चवर्गस्य पञ्चमः वर्णः कः ञ चछ जझ ञ ञ इति सः वर्णः अत्र उपधा वर्णः धातुद्वये अपि वर्तते कृञ्चधातौ रेफः अतिरिक्तः वर्तते तावदेव कथयति कृञ्चतौ अनुस्वारपरसवर्णसम्पन्नस्य नकारस्थानिकञकारस्य धातुपाठे निर्देशः इति नाम अनुस्वारः भवति तस्मात् परसवर्णत्वेन तत्र नकारस्थानिकञकारस्य धातुपाठे निर्देशः कृतः नाम मूलतः तत्र नकारः भवति क्रून च नैव कून च इत्यत्र एवं खलु तदनन्तरं तस्य नकारस्य अनुस्वारः भवति अनुस्वारानन्तरं तत्र परसवर्णत्वेन चकारः लभ्यते इति भावः कथयति धातुपाठे नकारजौ अनुस्वारपञ्चमौ इत्यभियुक्तत्वात् इति अभियुक्तवादात् एवं नाम नकारजौ अनुस्वारपञ्चमौ नाम अनुस्वारः वा अथवा अनुस्वारानन्तरं यः अनुस्वारस्य स्थाने परसवर्णत्वेन पञ्चमः वर्णः ञकारः लभ्यते सः अनुस्वारः सः च पञ्चमवर्णः नकारजः भवति नाम नकारस्य सकाशात् लभ्यते नाम मूलतः तत्र धातौ नकारः एव भवति नकारानन्तरं तस्य अनुस्वारः भवति अनुस्वारानन्तरं तस्य पञ्चमः वर्णः तत्र सर्वत्रापि अवगन्तव्यः यः परसवर्णत्वेन लभ्यते एवं कृञ्च इत्यत्रापि तथैव वर्तते कुञ्च इत्यत्रापि तथैव वर्तते कृञ्च इत्यत्रापि तथैव यद्यपि कुञ्चधातोः विषये एव व्याख्याता कथयन्नस्ति कृञ्चधातावपि सैव स्थितिः स्यात् इति चिन्तयामि यद्यपि नोक्तवान् परन्तु तथैव स्यात् खलु यतोहि अभियुक्तवादः यः वर्तते नाम नकारजौ अनुस्वारपञ्चमौ अभियुक्तवादः नाम विदुषां कश्चन वादः नाम विदुषां कश्चन वचनम् अथवा कश्चन सिद्धान्तः तैः एवम् उच्यते नाम इदमपि पाणिनीयव्यवस्थां दृष्ट्वा एव ते कथयन्ति तच्च अनुपदम् इतोपि अग्रे आधिक्येन स्फुटीभविष्यति अस्तु तदाह नाम एवं कथनेन तस्य प्रयोजनं किं नाम अत्र नकारः भवति इति कथनेन प्रयोजनं किम् अनिदिताम् इति मूले पश्यन्तु अनिदिताम् इति नलोपः कुच्यात् नाम तदेव तत्र अनिदितां हलोपधायाः इत्यनेन तस्य लोपः भवति इति भावः लिटः अयं विषयः क्षन्तव्यः
आशीर्लिङ्गः अयं विषयः अत्र आरब्धः वर्तते। आशीर्लिङ्गं यावत् आदौ अन्यानि रूपाणि अपि वदामः, ततः परम् अग्रे पठिष्यामः। सम्यक्। अथवा आम् एवमपि शक्यते, आदौ सिद्धान्तमेव पठामः, तदनन्तरं रूपाणि पठामः। अस्तु, तर्हि अग्रे सरामः। किं कथयति? अनिदितां हरवधायाः ङिति इत्यनेन तत्र ङिति परतः आशीर्लिङ्गि, यतोहि कित् परकत्वं तत्र भवति इति कृत्वा कुञ्च इत्यत्र यः नकारः यः परसवर्णत्वेन श्रूयमाणः वर्तते, तस्य लोपः भवति। अतः कुच्यात् कुच्यास्तां कुच्यासुः एवं रूपाणि भवन्ति। कुञ्च्यात् कुञ्च्यास्तां कुञ्च्यासुः इत्येवं रूपाणि तु न भवन्ति इति भावः। अग्रे कथयति, अनुस्वारपरसवर्णयोः असिद्धतया नकारस्य सत्त्वेन, नाम अनिदिताम् इति सूत्रदृष्टौ अनुस्वारविधानं नास्ति, परसवर्णविधानमपि नास्ति। अनिदिताम् इति सूत्रं तु नकारमेव तत्र पश्यति, अतः नकारस्य सत्त्वेन आशीर्लिङ्गि अनिदिताम् इति लोपे कुच्यात् इति रूपम् इत्यर्थः। सम्यक्। अग्रे कथयति, लिटितु चुकुञ्च चुकुञ्चतुः इत्यादौ पित्वेन संयोगात् परत्वेन च कित्वा भावात् न लोपो न भवति। संयोगः अस्ति, अतः न लोपः, लिटि न भवति। कथयति, क्रुञ्च धातुस्तु स्वाभाविकञकारोपध एव। ओह, तथा वा? क्रुञ्च धातुः यः वर्तते तत्र तु स्वाभाव्येनैव ञकारः वर्तते। तत्र विद्यमानः ञकारः नकारस्य सकाशात् न लब्धः वर्तते। तदेव कथयति अग्रे, न तु अनुस्वारपरसवर्णसम्पन्न ञकारोपध इति परेश्च घाङ्कयोः इति सूत्रे भाष्ये कैयटयोः स्थितं। नाम एतादृशाः अपवादाः अपि सन्ति। क्रुञ्च इत्यत्र ञकारः नकारस्य सकाशात् न लब्धः, अतः तत्र लोपः न भवति, तत्र क्रुञ्चात् इत्येव भवति। परन्तु कुच्यात् कुञ्च इति धातौ तु ञकारः नकारसकाशात् लब्धः, तस्य तु अनिदिताम् इत्यनेन लोपः भवति इति भाष्ये कैयटे च अयं विचारः तत्र कृतः वर्तते इति भावः। सम्यक् कथयति, अतः तस्य आशीर्लिङ्गि अनिदिताम् इति न लोपस्य न प्रसक्तिः इति अभिप्रेत्य उदाहरति क्रुञ्चात् इति। कथयति, ञकाररहितपाठस्तु, नाम कुच्यात् इति पाठः क्रुञ्चधातोः आशीर्लिङ्गि, ञकाररहितपाठस्तु प्रामादिकः इति शब्देन्दुशेखरे स्थितं। शब्देन्दुशेखरे अयं पाठः प्रामादिकः वर्तते इति विविधैः प्रमाणैः तत्र प्रतिपादितं वर्तते। अतः अधिकविस्तररूपेण ज्ञानाय अस्माभिः शेखरग्रन्थः द्रष्टव्यः। सम्यक् भवतु नाम। अग्रे अग्रिमस्य धातोः पठनात् पूर्वं सिद्धान्तः अस्माभिः ज्ञातः। नाम कुञ्च क्रुञ्च इति द्वयोः अपि धातोः यः सिद्धान्तः, सः सिद्धान्तः अस्माभिः ज्ञातः, श्रुतश्च। अधुना वयं द्वयोः अपि धातोः रूपाणि वदामः आदौ। सम्यक्। तर्हि कुञ्चधातोः कुञ्चति कुञ्चतः, कुञ्चन्ति कुञ्चसि कुञ्चतः, कुञ्चत कुञ्चथ, कुञ्चामि कुञ्चावः, कुञ्चामः इत्येवं रीत्या रूपाणि अत्र ज्ञेयानि। एवं खलु? लिटि तु न भवति इति उक्तमेव, तत्र कारणमपि उक्तं। यतोहि किद्वद्भावः एव न भवति, असंयोगात् लिट् क्रियते, यतोहि संयोगात् परतः अत्र लिट् भवति इति। अतः न लोपः तत्र किमस्ति तद् अनितां हलुपदायाः ङिति इति शब्दाधिकारे यत् सूत्रम् अस्माभिः पठितमासीत्, तस्य अत्र प्रवृत्तिरपि न भवति इति भावः। अतः तत्र चुकुञ्च चुकुञ्चतुः चुकुञ्चुः गुणोऽपि न भवति, यतोहि उपधायाम् उकारः नास्ति, उपधाभूतः उकारः नास्ति। चुकुञ्चिथ चुकुञ्चथुः चुकुञ्च चुकुञ्च चुकुञ्चिव चुकुञ्चिम। सम्यक्। लुटि कुञ्चिता कुञ्चितारो कुञ्चितारः कुञ्चितासि कुञ्चितास्थः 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 कुञ्चितास्मि कुञ्चितास्वः कुञ्चितास्मः। लृट् कुञ्चिष्यति कुञ्चिष्यतः कुञ्चिष्यन्ति कुञ्चिष्यसि कुञ्चिष्यतः कुञ्चिष्यथः कुञ्चिष्यामि कुञ्चिष्यावः कुञ्चिष्यामः। लोट् कुञ्चतु कुञ्चतात् कुञ्चतां
कुञ्चन्तु कुञ्च कुञ्चतात् कुञ्चतं कुञ्चत कुञ्चानि कुञ्चाव कुञ्चाम लङ् अकुञ्चत् अकुञ्चताम् अकुञ्चन् अकुञ्चः अकुञ्चतम् अकुञ्चता अकुञ्चम् अकुञ्चाव अकुञ्चाम लिङ् कुञ्चेत कुञ्चेतां कुञ्चेयुः कुञ्चेः कुञ्चेतं कुञ्चेत कुञ्चेयं कुञ्चेव कुञ्चेम आशीर्लिङ्गे न लोपः भवति इत्युक्तं खलु अतः कुच्यात् कुच्यास्तां कुच्यासुः कुच्याः कुच्यास्तं कुच्यास्त कुच्यासं कुच्यास्व कुच्यास्म तदनन्तरं लुङ् अकुञ्चीत् अकुञ्चिष्टाम् अकुञ्चिषुः अकुञ्चीः अकुञ्चिष्टम् अकुञ्चिष्ट अकुञ्चिषम् अकुञ्चिष्व अकुञ्चिष्म ततः लृङ् अकुञ्चिष्यत् अकुञ्चिष्यताम् अकुञ्चिष्यन् अकुञ्चिष्यथा अनैव अकुञ्चिष्यः अकुञ्चिष्यतम् अकुञ्चिष्यत अकुञ्चिष्यम् अकुञ्चिष्याव अकुञ्चिष्याम सम्यक् तदनन्तरं कृञ्च इति धातुः अग्रे सम्यक् तस्य कृञ्चति कृञ्चतः कृञ्चन्ति कृञ्चसि कृञ्चथः कृञ्चथः कृञ्चामि कृञ्चावः कृञ्चामः लिट् चुक्रुञ्च चुक्रुञ्चतुः चुक्रुञ्चुः चुक्रुञ्चिथ चुक्रुञ्चथुः चुक्रुञ्च चुक्रुञ्च चुक्रुञ्चिव चुक्रुञ्चिम ततश्च लुट् कृञ्चिता कृञ्चितारो कृञ्चितारः कृञ्चितासि कृञ्चितास्थः कृञ्चितास्थः कृञ्चितास्मि कृञ्चितास्वः कृञ्चितास्मः लृट् कृञ्चिष्यति कृञ्चिष्यतः कृञ्चिष्यन्ति कृञ्चिष्यसि कृञ्चिष्यथः कृञ्चिष्यथः कृञ्चिष्यामि कृञ्चिष्यावः कृञ्चिष्यामः लोट् कृञ्चतु कृञ्चतात् कृञ्चतां कृञ्चन्तु कृञ्च कृञ्चतात् कृञ्चतं कृञ्चत कृञ्चानि कृञ्चाव कृञ्चाम लङ् अकृञ्चत् अकृञ्चताम् अकृञ्चन् अकृञ्चथ नैव अकृञ्चः एवं खलु अकृञ्चः अकृञ्चतम् अकृञ्चत अकृञ्चम् अकृञ्चाव अकृञ्चाम लिङ् कृञ्चेत् कृञ्चेतां कृञ्चेयुः कृञ्चेः कृञ्चेतं कृञ्चेत कृञ्चेयं कृञ्चेव कृञ्चेम ततश्च आशीर्लिङि तत्र न लोपः न भवति इत्युक्तं खलु भाष्यप्रामाण्यम् आदाय अतः नाम शेखरे च तथा प्रतिपादितम् अतः कृञ्चात् इत्येव अतः तत्र अवधानं कर्तव्यं कृञ्चात् कृञ्चास्तां कृञ्चासुः कृञ्चाः कृञ्चास्तं कृञ्चास्त कृञ्चासं कृञ्चासु कृञ्चास्म तदनन्तरं तत्र लुङ्लकारः अकृञ्चीत् अकृञ्चिष्टाम् अकृञ्चिषुः अकृञ्चीः अकृञ्चिष्टम् अकृञ्चिष्ट अकृञ्चिषम् अकृञ्चिष्व अकृञ्चिष्म लृङ् अकृञ्चिष्यत् अकृञ्चिष्यताम् अकृञ्चिष्यन् अकृञ्चिष्यः अकृञ्चिष्यतम् अकृञ्चिष्यत अकृञ्चिष्यम् अकृञ्चिष्याव अकृञ्चिष्याम सम्यक् इति एतद्धातुद्वयगतः विशेषः कौटिल्य अल्पिभावयोः अस्तु अग्रे चतुरशीत्यधिकशततमः धातुः नैव सप्ताशीत्यधिकशततमः धातुः लुञ्च् इति एवं खलु अतः तत्र लुञ्चेति अयमपि नोपधः नाम नकारोपधः वर्तते एषः अनुस्वारपरसवर्णसम्पन्नस्य ञकारस्य निर्देशः सम्यक् कथयति तथा च आशीर्लिङ्गे अनिदिताम् इति न लोपः तदाह लुच्यात् अस्तु वयमादौ अन्येषामपि रूपाणाम् अत्र विशेषं कथयामः व्याख्याता तु यत्र नाम ग्रन्थकारस्तु यत्र विशेषः वर्तते तत्रैव कथयन् अस्ति भवतु नाम अतः लुञ्चति लुञ्चतः लुञ्चन्ति लुञ्चसि लुञ्चतः लुञ्चथ लुञ्चामि लुञ्चावः लुञ्चामः सम्यक् अपनयनार्थे इदं भवति सम्यक् अग्रे
ततश्च अयमपि सकर्मकः सेट् च वर्तते। लिटि कथं रूपाणि? लुलुञ्च लुलुञ्चतुः लुलुञ्चुः लुलुञ्चितः लुलुञ्चथुः लुलुञ्च लुलुञ्च लुलुञ्चिव लुलुञ्चिम। लुट् लुञ्चिता लुञ्चितारो लुञ्चितारः लुञ्चितासि लुञ्चितास्थः लुञ्चितास्थः लुञ्चितास्मि लुञ्चितास्वः लुञ्चितास्मः। लृट् लुञ्चिष्यति लुञ्चिष्यतः लुञ्चिष्यन्ति लुञ्चिष्यसि लुञ्चिष्यथः लुञ्चिष्यथ लुञ्चिष्यामि लुञ्चिष्यावः लुञ्चिष्यामः। सम्यक्। लोट् लुञ्चतु लुञ्चतात् लुञ्चतां लुञ्चन्तु लुञ्च लुञ्चतात् लुञ्चतं लुञ्चतल् लुञ्चानि लुञ्चाव लुञ्चाम। लङ् अलुञ्चत् अलुञ्चताम् अलुञ्चन् अलुञ्चः अलुञ्चतम् अलुञ्चत अलुञ्चम् अलुञ्चाव अलुञ्चाम। लिङ् लुञ्चेत् लुञ्चेतां लुञ्चेयुः लुञ्चेः लुञ्चेतं लुञ्चेत लुञ्चेयं लुञ्चेव लुञ्चेम। आशीर्लिङ् लुच्यात् एवं खलु अनिदितां हलोधायाः इति भविष्यति किल। लुच्यात् लुच्यास्तां लुच्यासुः लुच्याः लुच्यास्तं लुच्यास्त लुच्यासं लुच्यास्व लुच्यास्म। तदनन्तरं लुङ् अलुञ्चीत् अलुञ्चिष्टाम् अलुञ्चिषु अलुञ्चीः अलुञ्चिष्टम् अलुञ्चिष्टा उत्तमपुरुषे अलुञ्चिषम् अलुञ्चिष्व अलुञ्चिष्म। तदनन्तरं लृङ्लकारः अलुञ्चिष्यत् अलुञ्चिष्यताम् अलुञ्चिष्यन् अलुञ्चिष्यः अलुञ्चिष्यतम् अलुञ्चिष्यत अलुञ्चिष्यम् अलुञ्चिष्याव अलुञ्चिष्याम। सम्यक्। व्याख्याता कथयति एवम् अञ्चुतः तोरपि द्रष्टव्यम् इति कथयति। तत्र मूले अञ्चुगतिपूजनयोः इति गत्यर्थे पूजार्थे च भवति। तस्य अच्यात् इति कथयन्नस्ति। अग्रे किमुक्तं मूले गतौ न लोपः पूजायां तु अञ्च्यात् नाञ्चेः पूजायाम् इति शब्दाधिकारप्रकरणे सूत्रं पठितं खलु भवन्तः स्मरेयुः। गत्यर्थके एव लोपः। एतमेकं धातुमादाय अस्माभिः तत्र 27,500 रूपाणि साधितानि आसन् गवाञ्च इत्यत्र इति स्मरेयुः इति अहं विश्वसिमि। भवतु। आम् तर्हि अग्रे आदौ गत्यर्थपक्षे रूपाणि वदामः। यद्यपि तत्र आशीर्लिङ्गे एव भेदः वर्तते, अन्यत्र तु समाना गतिः। अतः आशीर्लिङ्गः रूपाणि तत्रैव कथयामः। अतः तन्मूले उक्तमपि खलु गतौ न लोपः पूजायां तु अञ्च्यात् इति। व्याख्याता तदेव कथयन्नस्ति। पूजायां तु दिनाञ्चेः पूजायाम् इति निषेधः इति भावः। सम्यक्। अस्तु तर्हि कथयामः। अर्थद्वयेपि रूपाणि कथयामः। आशीर्लिङ्गे विशेषः अस्ति, तत् अस्माभिः ज्ञातः एव। रूपभेदः भविष्यति तावदेव। आम् तत्र लटि अञ्चति अञ्चतः अञ्चन्ति अञ्चसि अञ्चतः अञ्चतः अञ्चामि अञ्चावः अञ्चामः। लिटि तत्र द्विहल् खलु वयं धातु। अतः तत्र तस्मान् नुड्द्विहलः इत्यनेन नुडागमः भविष्यति। अञ्च अञ्च अ अञ्च अ अत आदेः आ अञ्च अ तस्मान् नुड्द्विहलः। आन अञ्च आ आनञ्च आनञ्च आनञ्चतुः आनञ्चुः आनञ्चतिः आनञ्चितः आनञ्चतुः आनञ्च आनञ्च आनञ्चिव आनञ्चिम। सम्यक्। ततः लुट् अञ्चिता अञ्चितारो अञ्चितारः अञ्चितासि अञ्चितास्थः अञ्चितास्थः अञ्चितास्मि अञ्चितास्वः अञ्चितास्मः। लृट् अञ्चिष्यति अञ्चिष्यतः अञ्चिष्यन्ति अञ्चिष्यसि अञ्चिष्यथः अञ्चिष्यथः अञ्चिष्यामि अञ्चिष्यावः अञ्चिष्यामः। सम्यक्। ततः लोट् अञ्चतु अञ्चतात् अञ्चताम् अञ्चन्तु अञ्च अञ्चतात् अञ्चतम् अञ्चत अञ्चानि अञ्चाव अञ्चाम। लङ्लकारे अजादित्वात् आडागमः आडजातीनाम् इत्यनेन। अतः आञ्चत् आञ्चताम् आञ्चन् आञ्चः आञ्चतम् आञ्चत आञ्चम् आञ्चाव आञ्चाम। ततश्च विधिलिङ् लकारः अञ्चेत् अञ्चेयातां नैव अञ्चेत् अञ्चेताम् अञ्चेयुः अञ्चेः अञ्चेतम् अञ्चेत अञ्चेयम् अञ्चेव अञ्चेम। आशीर्लिङ्गे द्विविधानि रूपाणि एवं
खलु गत्यर्थके न लोपः। तत्र कथं रूपाणि अच्यात् अच्यास्ताम् अच्यासुः अच्याः अच्यास्तम् अच्यास्त अच्यासम् अच्यास्व अच्यास्म। पूजापक्षे पूजार्थपक्षे तत्र तदेव अनिदितां हलुकुदायाः इत्यस्य निषेधः नाञ्चैः पूजायामिति प्रवर्त्स्यति। अतः अंच्यात् अंच्यास्ताम् अंच्यासुः अंच्याः अंच्यास्तम् अंच्यास्त अंच्यासम् अंच्यास्व अंच्यास्म इति इमानि अपि रूपाणि तत्र भविष्यन्ति। सम्यक्। ततः तत्र लुङि आञ्चीत् आञ्चीत् आञ्चिष्टाम् आञ्चिषुः आञ्चीः आञ्चिष्टम् आञ्चिष्टा आञ्चिषम् आञ्चिष्व आञ्चिष्म। लृङि आञ्चिष्यत् आञ्चिष्यताम् आञ्चिष्यन् आञ्चिष्यः आञ्चिष्यतम् आञ्चिष्यत आञ्चिष्यम् आञ्चिष्याव आञ्चिष्याम। सम्यक्। अग्रे व्याख्याता कथयति वञ्चु चञ्चु तञ्चु इति मूले पश्यन्तु। वञ्चु चञ्चु तञ्चु त्वञ्चु इत्यपि अस्ति खलु। अग्रे मृञ्चु म्लुञ्चु मृचु म्लुचु कत्यर्थाः कति सन्ति? वञ्चु चञ्चु तञ्चु त्वञ्चु मृञ्चु म्लुञ्चु मृचु म्लुचु अष्टौ वर्तन्ते। कथयति व्याख्याता आद्याः षड् नोपधाः तदेव नकारस्य परसवर्णत्वेन तत्र ञकारः श्रूयते इति भावः। अनुस्वारपरसवर्णाभ्यां ञकारनिर्देशः तदेव नाम आद्येषु पञ्चसु। कथयति तथा च तेषाम् आशीर्लिङ्गे अनिदितामिति न लोपः तदाह वच्यात् इति नाम आशीर्लिङ्गे न लोपः भविष्यति। वच्यात् चच्यात् तत्यात् त्वच्यात् इति। लुङि अम्लुञ्चीत् अम्लुञ्चीदिति नोपधयोः रूपं सिज्लोपः। सम्यक्। अम्लुञ्चीत् अम्लुञ्चीत् तत्र नोपधौ द्वौ पठितौ खलु। मृञ्च म्लुञ्च इति। ततश्च मृचु म्लुचु इत्येतस्मिन् विषये तु विशेषः अग्रे कथयिष्यते। तर्हि वयं किं कुर्मः? वयम् अधुना तत्र पूर्वं यानि रूपाणि वर्तन्ते तेषां नाम ये धातवः वर्तन्ते नाम मृञ्चु इति धातोः पूर्वं ये धातवः पठिताः तेषां धातूनां विषये विशेषं पठामः। नाम तेषां रूपाणि आदौ वदामः। जिरुस्तम्भुः इत्यादि यत् सूत्रमग्रे आरभ्यमाणं वर्तते तत्र विकल्पेन रूपद्वयं भविष्यति। तद्वयम् अग्रे पठिष्यामः। अतः आदौ मृञ्चु इति धातोः पूर्वमेव नाम मृञ्चु इति धातोः पूर्वं यावन्तः धातवः उक्ताः वर्तन्ते तेषां धातूनां रूपाणि आदौ अत्र कथयामः। सम्यक्। यतोहि मृच् अपि च म्लुञ्च् इति अनयोः मृच् म्लुञ्च् अनयोः एवं तत्र लुङि कश्चन विशेषः वर्तते तद् अग्रे वक्ष्यते। अतः एवं मृञ्च म्लुञ्च इति न मृच् म्लुच् इति अनयोः विशेषः वर्तते। अतः वयं म्लुञ्चु इति धातुं यावत् रूपाणि यानि वर्तन्ते तानि रूपाणि वदामः। सम्यक्। अस्तु। तर्हि एषु अष्टसु प्रथमः कः? वञ्चु इति अस्ति। कथं रूपाणि? उदित् अयं धातुः वर्तते तस्य भिन्नं फलं वर्तते। वयम् आदौ अत्र अस्य धातोः रूपाणि वदामः। कथयति मूले लटः तु रूपं न दत्तं वर्तते। तानि लडादीनि रूपाणि अस्माभिः एव ज्ञेयानि। वञ्चति वञ्चतः वञ्चन्ति वञ्चसि वञ्चथः वञ्चथः वञ्चामि वञ्चामः वञ्चामः वञ्चामि वञ्चावः वञ्चामः। सम्यक्। ततः तत्र लिटि ववञ्च ववञ्चतुः ववञ्चुः ववञ्चितः ववञ्चत्थुः ववञ्च ववञ्च ववञ्चिव ववञ्चिम। लुटि वञ्चिता वञ्चितारो वञ्चितारः वञ्चितासि वञ्चितास्थः वञ्चितास्थ वञ्चितास्मि वञ्चितास्वः वञ्चितास्मः। लृटि
वञ्चिष्यति वञ्चिष्यतः वञ्चिष्यन्ति वञ्चिष्यसि वञ्चिष्यतः वञ्चिष्यतः वञ्चिष्यामि वञ्चिष्यावः वञ्चिष्यामः। लोटि वञ्चतु वञ्चतात् वञ्चतां वञ्चन्तु एवं खलु। वञ्च वञ्चतं वञ्चता वञ्चतं वञ्चत वञ्चानि वञ्चाव वञ्चामः। लङ् अवञ्चत् अवञ्चेत् नैव अवञ्चत् अवञ्चताम् अवञ्चन् अवञ्चः अवञ्चतम् अवञ्चत अवञ्चम् अवञ्चाव अवञ्चामः। ततः अग्रे लिङ् अर्थात विधिलिङ्। वञ्चेत वञ्चेतां वञ्चेयुः वञ्चेः वञ्चेतं वञ्चेत वञ्चेयं वञ्चेव वञ्चेम। आश्रलिङ् अनिदिताम् इति प्रवर्तते इति खलु। मूले अपि एकमेकं रूपं दत्तं खलु। तत्र वच्यात् इति। अतः वच्यात् वच्यास्तां वच्यासुः वच्याः वच्यास्तं वच्यास्त वच्यासं वच्यास्तां वच्यासं वच्यास्व वच्यास्म। लुङि अवञ्चित अवञ्चिष्टाम् अवञ्चिषुः अवञ्चिः अवञ्चिष्टम् अवञ्चिष्ट अवञ्चिषम् अवञ्चिष्व अवञ्चिष्म। लृङि अवञ्चिष्यत् अवञ्चिष्यताम् अवञ्चिष्यन् अवञ्चिष्यः अवञ्चिष्यतम् अवञ्चिष्यत अवञ्चिष्यम् अवञ्चिष्याव अवञ्चिष्यामः। सम्यक्। ततश्च चञ्चु इति धातुः अस्ति अग्रे एवं खलु। 90-शततमः धातुः। अतः कथं रूपाणि लटि चञ्चति चञ्चतः चञ्चन्ति चञ्चसि चञ्चतः चञ्चतः चञ्चामि चञ्चावः चञ्चामः। तदनन्तरं तत्र लिटि चचञ्च चचञ्चतुः चचञ्चुः चचञ्चितः चचञ्चथुः चचञ्चथ चचञ्च चचञ्च चचञ्चिव चचञ्चिम। लुट् चञ्चिता चञ्चितारो चञ्चितारः चञ्चितासि चञ्चितास्थः चञ्चितास्थः चञ्चितास्मै चञ्चितास्वः चञ्चितास्मः। लृट् चञ्चिष्यति चञ्चिष्यतः चञ्चिष्यन्ति चञ्चिष्यसि चञ्चिष्यतः चञ्चिष्यतः चञ्चिष्यामि चञ्चिष्यावः चञ्चिष्यामः। लोट् चञ्चतु चञ्चतात् चञ्चतां चञ्चन्तु चञ्च चञ्चतं चञ्च चञ्चतात् चञ्चतां चञ्चत चञ्चानि चञ्चाव चञ्चामः। लङ् अचञ्चत् अचञ्चताम् अचञ्चन् अचञ्चः अचञ्चतम् अचञ्चत अचञ्चम् अचञ्चाव अचञ्चामः। लिङ् चञ्चेत् चञ्चेतां चञ्चेयुः चञ्चेः चञ्चेतं चञ्चेत चञ्चेयं चञ्चेव चञ्चेम। आशिलिङ् चच्यात् चच्यास्तां चच्यासौ चच्याः अत्रापि अनिदितां मूले च रूपम् एकं दत्तम् अस्ति चच्यात्। चच्यात् चच्यास्तां चच्यासौ चच्याः चच्यास्तं चच्यास्त चच्यासं चच्यासौ चच्यास्म। लुङ् अचञ्चित् अचञ्चिष्टाम् अचञ्चिषुः अचञ्चिः अचञ्चिष्टम् अचञ्चिष्ट अचञ्चिषि अचञ्चिष्वहि अचञ्चिष्महि। लृङि अचञ्चिष्यत् अचञ्चिष्यताम् अचञ्चिष्यन् अचञ्चिष्यः अचञ्चिष्यतम् अचञ्चिष्यत अचञ्चिष्यम् अचञ्चिष्याव अचञ्चिष्यामः। सम्यक्। तदनन्तरं तत्र अग्रे भवति धातुः तन्तु इति 91-शततमः धातुः भवति। तस्य कथं रूपाणि। तञ्चु तञ्चु इति धातुः खलु। तञ्चु तञ्चति तञ्चतः तञ्चन्ति तञ्चसि तञ्चथः तञ्चथ तञ्चामि तञ्चावः तञ्चामः। ततः लिट् ततञ्च ततञ्चतुः ततञ्चुः ततञ्चितः ततञ्चथुः ततञ्च ततञ्च ततञ्चिव ततञ्चिम। लुट् तञ्चिता तञ्चितारु तञ्चितारः तञ्चितासि तञ्चितास्थः तञ्चितास्थ तञ्चितास्मै तञ्चितास्वः तञ्चितास्मः। लृट् तञ्चिष्यति तञ्चिष्यतः तञ्चिष्यन्ति तञ्चिष्यसि तञ्चिष्यतः तञ्चिष्यतः तञ्चिष्यामि तञ्चिष्यावः तञ्चिष्यामः। ततः लोट् तञ्चतु तञ्चतात् तञ्चतां तञ्चन्तु तञ्च तञ्चतात् तञ्चतं तञ्चत तञ्चानि तञ्चाव तञ्चामः। सम्यक्। तदनन्तरं विधिलिङ् नैव लङ् लकारः अतञ्चत् अतञ्चताम् अतञ्चन् अतञ्चः
अतञ्चतम् अतञ्चत अतञ्चम् अतञ्चाव अतञ्चाम। ततः विधिलिङ् तञ्चेत् तञ्चेतां तञ्चेयुः तञ्चेः तञ्चेतं तञ्चेत तञ्चेयं तञ्चेव तञ्चेम। आशीर्लिङ्गे न लोपः स्मर्तव्यः अनिदिताम् इत्यनेन। अतः तच्चात् तच्चास्तां तच्चासुः तच्चाः तच्चास्तं तच्चास्त तच्चासं तच्चास्व तच्चास्म। ततः लुङ् अतञ्चीत् अतञ्चिष्टाम् अतञ्चिषुः अतञ्चीः अतञ्चिष्टम् अतञ्चिष्ट अतञ्चिषम् अतञ्चिष्व अतञ्चिष्म। ततः लृङ् अतञ्चिष्यत् अतञ्चिषताम् अतञ्चिषन् अतञ्चिष्यः अतञ्चिषतम् अतञ्चिषत अतञ्चिष्यम् अतञ्चिष्याव अतञ्चिष्याम। सम्यक्। ततः तदनन्तरं त्वञ्च इति त्वञ्चु इत्यपि धातुः अस्ति खलु, तस्यापि रूपाणि वदामः। त्वञ्चति त्वञ्चत्तः त्वञ्चन्ति त्वञ्चसि त्वञ्चतः त्वञ्चतः त्वञ्चामि त्वञ्चावः त्वञ्चामः। लिटि तत्त्वञ्च तत्त्वञ्च तत्त्वञ्चत्तुः तत्त्वञ्चुः तत्त्वञ्च तत्त्वञ्चितः तत्त्वञ्चथुः तत्त्वञ्चत् तत्त्वञ्च तत्त्वञ्चिव तत्त्वञ्चिम। लुट् त्वञ्चिता त्वञ्चितारो त्वञ्चितारः त्वञ्चितासि त्वञ्चितास्थः त्वञ्चितास्थः त्वञ्चितास्मि त्वञ्चितास्वः त्वञ्चितास्मः। लृट् त्वञ्चिष्यति त्वञ्चिष्यतः त्वञ्चिष्यन्ति त्वञ्चिष्यसि त्वञ्चिष्यतः त्वञ्चिष्यतः त्वञ्चिष्यामि त्वञ्चिष्यावः त्वञ्चिष्यामः। लोट् त्वञ्चतु त्वञ्चतात् त्वञ्चतां त्वञ्चन्तु त्वञ्च त्वञ्चतात् त्वञ्चतं त्वञ्चत त्वञ्चानि त्वञ्चाव त्वञ्चाम। लङ् अत्वञ्चत् अत्वञ्चताम् अत्वञ्चन् अत्वञ्चः अत्वञ्चतम् अत्वञ्चत अत्वञ्चम् अत्वञ्चाव अत्वञ्चाम। ततः लिङ् त्वञ्चेत् त्वञ्चेतां त्वञ्चेयुः त्वञ्चेः त्वञ्चेतं त्वञ्चेत त्वञ्चेयं त्वञ्चेव त्वञ्चेम। आशीर्लिङ् न लोपः भविष्यति। मूले त्वच्यात् इति एकं रूपम् अपि दत्तं वर्तते। अतः तत्र त्वच्यात् त्वच्यास्तां त्वच्यासुः त्वच्याः त्वच्यास्तं त्वच्यास्त त्वच्यासं त्वच्यास्व त्वच्यास्म। लुङ् अत्वञ्चीत् अत्वञ्चिष्टाम् अत्वञ्चिषुः अत्वञ्चीः अत्वञ्चिष्टम् अत्वञ्चिष्ट अत्वञ्चिषि नैव अत्वञ्चिषम् अत्वञ्चिष्व अत्वञ्चिष्म। लृङ् अत्वञ्चिष्यत् अत्वञ्चिष्यताम् अत्वञ्चिष्यन् अत्वञ्चिष्यः अत्वञ्चिष्यत्तम् अत्वञ्चिष्यत अत्वञ्चिष्यन् अत्वञ्चिष्याव अत्वञ्चिष्याम। सम्यक्। अग्रे धातुः वर्तते मृञ्च इति। ततः मृञ्च इति मृञ्चु इति उदित् धातुः अस्ति खलु। 93 धातुः एषः। अतः तस्यापि रूपाणि वदामः। मृञ्चति मृञ्चतः मृञ्चन्ति मृञ्चसि मृञ्चतः मृञ्चतः मृञ्चामि मृञ्चावः मृञ्चामः। लुटि मुम्रुञ्च एवं खलु। मुम्रुञ्च मुम्रुञ्चत्तुः मुम्रुञ्चुः मुम्रुञ्च मुम्रुञ्चितः मुम्रुञ्चथुः मुम्रुञ्च मुम्रुञ्च मुम्रुञ्चिव मुम्रुञ्चिम। लुट् मृञ्चिता मृञ्चितारो मृञ्चितारः मृञ्चितासि मृञ्चितास्थः मृञ्चितास्थः मृञ्चितास्मि मृञ्चितास्वः मृञ्चितास्मः। लृट् मृञ्चिष्यति मृञ्चिष्यतः मृञ्चिष्यन्ति मृञ्चिष्यसि मृञ्चिष्यतः मृञ्चिष्यथः मृञ्चिष्यामि मृञ्चिष्यावः मृञ्चिष्यामः। तदनन्तरं लोट् मृञ्चतु मृञ्चतात् मृञ्चतां मृञ्चन्तु मृञ्चतात् मृञ्चतं मृञ्चतं मृञ्चानि मृञ्चाव मृञ्चाम। लङ् अमृञ्चत् अमृञ्चताम् अमृञ्चन् अमृञ्चः अमृञ्चतम् अमृञ्चत अमृञ्चम् अमृञ्चाव अमृञ्चाम। ततः लिङि नाम विधिलिङि मृञ्चेत् मृञ्चेतां मृञ्चेयुः मृञ्चेः मृञ्चेतं मृञ्चेत मृञ्चेयं मृञ्चेव मृञ्चेव मृञ्चेम। तत्र लङि रूपं नैव आशीर्लिङि रूपं न लोपः भविष्यति। मृच्चात् मृच्चास्तां मृच्चासुः मृच्चाः मृच्चास्तं मृच्चास्त मृच्चासं मृच्चास्व मृच्चास्म। लुङः एकं रूपं मूले प्रदत्तं वर्तते अमृञ्चीत्। अमृञ्चीत् अमृञ्चिष्टाम् अमृञ्चिष्ट अमृञ्चीः अमृञ्चिष्टम् अमृञ्चिष्ट अमृञ्चिषि अमृञ्चिषम् अमृञ्चिष्व अमृञ्चिष्म। सम्यक्।
लृङि भवति अमृञ्चिष्यत् अमृञ्चिष्यतः अमृञ्चिष्यत् अमृञ्चिष्यताम् अमृञ्चिष्यन् अमृञ्चिष्यत् अमृञ्चिष्यः अमृञ्चिष्यतम् अमृञ्चिष्यत अमृञ्चिष्यम् अमृञ्चिष्याव अमृञ्चिष्याम। सम्यक्। इतः अग्रे धातुः वर्तते म्लुञ्चु, तस्य रूपाणि अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहर्तिमं तोष्ठूयमानोऽप्यगुणो विभुर्विजयतेतरां। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथपत्यन्ते तृतीयाध्यायगोचराः। एवञ्च अस्माकं क्रमे चतुस्सप्ततितमः एषः पाठः भवादिप्रकरणस्य सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः।